प्रजया प्रसुभिर्ब्रह्मवर्चसे नान्नादेन समेदया इदमग्नये जातवेदसे इदं न मम ॐ अयन्त इद्मात्मा जातवेदस्ति नेदस्य वर्धस्य चित्तवर्धय चास्मा प्रजया प्रसुभिर्ब्रह्मवर्चसे नान्नादेन समेदया इदमग्नये जातवेदसे इदं न मम ॐ अयन्त इद्मात्मा जातवेदस्य नेदस्य वर्धस्य चेदवर्धय चास्मान् प्रजया प्रसुभिर्ब्रह्मवर्चसे नान्नादेन समेदया इदमग्नये जातवेदसे इदं न मम ॐ अयन्त इद्मात्मा जातवेदस्य नेदस्य वर्धस्य चेदवर्धय चास्मान् प्रजया प्रसुभिर्ब्रह्मवर्चसे नान्नादेन समेदया इदमग्नये जातवेदसे इदं न मम तमीमये महागयो इदमग्नये पवमानाय इदं न मम ॐ भूर्भुवस्वः अग्ने पवस्व सभा अस्मे वर्चस्सु वीर्यं ददद्रैमयि पोषम् इदमग्नये पवमानाय इदं न मम ॐ भूर्भुवस्वः प्रजापतेन त्वदेतानन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्तु अस्तु वयं श्याम पतयोरयिणाम् इदं प्रजापतये इदं न मम ॐ तन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वैशाशिष्टाः यजिष्णो वनितमशोचचानो विश्वा देवशांसि मत् स्वाहा इदमग्नि वरुणाभ्याम् इदं न मम ओम सत्तन्नो अग्निवयो भवोति नेदिष्टो अस्चा उषसो उष्टौ अवयक्षन्नो वरुणं रराणो विमृलिकं सोनयेति इदमग्नि वरुणाभ्याम् इदं न मम ओम इमं मे वरुण दिववद्या च मृळया तामवशुराचके इदं वरुणाय इदं न मम ॐ तत्त्वायामि ब्रह्मणा वन्दमान् सदा शास्त्रो यजमानो हविर्भिः अयेळमानो वरुणेय बोद्धुलिशं समान अयुप्रमोषि इदं वरुणाय इदं न मम ॐ एते शतं वर्णये सहस्रं यज्ञा पाशा विदतामहन्त ते भिन्नो अद्य विष्णुर्विश्वे मुञ्चन्तु मर्तस्वर्गा इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरिद्य स्वर्गेभ्य इदं न मम ॐ अयश्चाग्ने अश्चन विशक्तिपात्रत्वमित्तमयासि अयानो यज्ञं बहस्ययानो देवीवेशगम् इदमग्नये आयसे इदं न मम ॐ उदुत्तमं वर्णपाशमस्वधवादमं मध्यमं सदाय अदावयमादित्या व्रते तवानागसु ऐतये श्यामा इदं वरुणायादित्याय दचे इदं न मम ॐ भवतन्न समनसौ सचेतसा परेपसौ मा यज्ञं हिगं शिष्टं मा यज्ञपतिं जातवेदसौ शिवो गौतमद्यन्न स्वाहा इदं जातवेदोभ्याम् इदं न मम प्रातःकाल हवन मंत्रालु ओम सूर्यो ज्योतिर्ज्योतिस्सूर्य ओम सूर्यो वर्चो ज्योतिर्वर्च ओम ज्योतिस्सूर्य सूर्यो ज्योति ओम सजुर्देवेन सवित्रा सजुर्षेन्द्रवच्च जुषाणो सूर्यो वेतु ओम भूरग्नये प्राणाय इदमग्नये प्राणाय इदं न मम ओम भूवर्वायवे अपानाय इदं वायवे अपानाय इदं न मम ओम स्वरादित्याय व्यानाय इदमादित्याय व्यानाय इदं न मम ओम भूर्भुवस्वरग्निवायुवादित्येभ्य प्राणापान व्यानेभ्य इदमग्निवायुवादित्येभ्य प्राणापान व्यानेभ्य इदं न मम ओम आपो ज्योतिरसोमृतं ब्रह्मभूस्वसरोम ओम यां मेधां देवगणा पितरच्चोपासते तया मामद्य मेधयाग्ने मेधाविनं कुरु ओम ओम अग्नेनय सुभदाराये अस्मान् विश्वानि देव वैनानि विद्वान् योदस्मज्जोराणमेनो भुष्टान्ते नम उक्तिं विधेम स्वाहा ओम भूर्भुवस्वः तस्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा
इदं सवित्रे इदं न मम आवजात वेदो लक्ष्मी मनपगामिनीं यश्चां हिरण्यं प्रभूतं गावो पुरुषाणां स्वाहा ओम अश्वपूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम अश्वपूर्णां रथमद्यां हस्तिनाद प्रमोदिनीं श्रियं देवी मुहह्वये श्रीर्मादेवीर्जुषताम् ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम कांसो स्मितां हिरण्यप्राकारमार्दां ज्वलन्तीं सुप्तां तर्पयन्तीं पद्मे स्मितां पद्मवर्णां तामिवोपह्वये श्रियम् ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि ओम चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके जेव दुष्टामुदारां तां पद्मनेमिं शरणमहं प्रपद्ये लक्ष्मीने नश्यतां तां वृणोमि भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्त्रववृक्षोदबिल्व तस्य फलानि तपसानुदन्तु मा यान्तारायाश्च भाग्यलक्ष्मी ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमे వావశిష్యతే స్వాహా ఆ కొబ్బరి కుడుకని మధ్యలో పెట్టండి మంచిగా ముక్కి పెట్టండి జయ బోలో యజ్ఞ రూప భగవానికి జయ బోలో యజ్ఞ రూప భగవానికి